गुरवे नमः। माता पितृ गुरुदेवतायै नमः। ప్రార్థనపూర్వక నమస్కారం సమర్పయామి. అందరు మంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబికే గౌరీ నారాయణి నమోస్తుతే. ఆచమ్యా మాధవాయ స్వాహ. మళ్ళీ ఆడవారికి ఉంది. ఓం కేశవాయ నమః. ఓం నారాయణాయ నమః. నారసింహాయ నమః. అచ్యుతాయ నమః. జనార్దనాయ నమః. ఉపేంద్ర. ఓం భువః, ఓం శువః, ఓం మహః, ఓం జనః, ఓం తపః, ఓం సత్యం, ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే వారాహీ దేవత సన్నిధౌ అస్మిన్ వర్తమానేన వ్యవహారిక చాంద్రమానేన శ్రీ పరాభవనామ సంవత్సరే ఉత్తరాయణే వర్ష ఋతు ఆ గ్రీష్మ ఋతు ఆషాఢమాసే శుక్లపక్షే ప్రతిపత్తిథౌ వాసరः వాసరస్తు సౌమ్యవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగ శుభకరణ ఏవం గుణ విశేషణ భక్తజనానీకానాం ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం శ్రీ కైవల్యాకృతి సేవా సమితి జనజన అభివృద్ధ్యర్థం చెప్పండి, ఫలసిద్ధ్యర్థం మమ మనోభీష్ట ఫలసిద్ధ్యర్థం యావత్ మానవాళి చెప్పండి అందరూ కూడా యావజ్జీవ సౌమంగళ్య అధికార యోగ్యత ఫలసిద్ధ్యర్థం. అందరూ చెప్పండి, వారాహీ దేవత నవరాత్రి మహోత్సవ ప్రథమ దివసే సాయంకాల అర్చనే మమ సహకుటుంబస్య మమ వృత్తి వ్యాపార వ్యవసాయ అభివృద్ధ్యర్థం మమ మనోభీష్ట ఫలసిద్ధ్యర్థం స్థానేషు స్థితాః స్థైస్థైః క్రియమాణ కరిష్యమాణ వర్తమాన వర్తిష్యమాణ ఆగామి సూచిత సర్వారిష్ట పరిహార ద్వారా శుభస్థాన ఫలావాప్త్యర్థం పెట్టండి. ఓం కలశ పూజ మీ అందరికీ గంధం ఇచ్చుంటారు. దాంట్లో కొద్దిగా నీరు వేసుకొని ఆడవారు ఆ గ్లాస్ చుట్టూ కూడా గంధం రాసి మూడు బొట్లు పెట్టండి. దాంట్లో రెండు అక్షింతలు వేసుకోండి, ఒక చిన్న పువ్వు వేసుకోండి. తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగుణాస్పదాః కుక్షౌ సాగరాత్ సర్వే సామవేదోఖ్య అథర్వణः అంగైష సహితాः సర్వే కలశ అంబు సమాస్థితः. ఓం చేపట్టండి. ఓం ఆపో వా ఇదగం సర్వం విశ్వా భూతాన్యాపః ప్రాణా వా ఆపః పశవ ఆపో నియే చ యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. కావేరి తుంగభద్రా చ కృష్ణవేణ్యా చ గౌతమి భాగీరథి విఖ్యాత పంచగంగా ప్రకీర్తిత ఆయాంతో దేవీ పూజార్థం. చూడండి, తర్వాత అందరూ కూడా ఆ పసుముద్దకి కొద్దిగా కుంకుమ పెట్టండి. మీరందరూ కూడా ఆడవారు కొద్దిగా కుంకుమ తీసుకొని. రాజశ్యామల వారాహీ లలితా పరాభట్టారికా దేవ్యే నమో నమః. ధ్యాయామి హిరణ్యవర్ణాం హరిణీం సువర్ణైతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం సూర్యశశాంకవన్యనయనం వందే ముకుందప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం వాగర్ధావివ సంపృక్తో దేవతాయై నమో నమః. నమో నమస్కారాంజలిం సమర్పయామి. ఓం తాం ఆవహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయం పురుషానహం శ్రీర్మా దేవే దుషతాం. చెప్పండి, సురాసురా. महामौली माला माणिक्य कांतिभिः विराजिता पदद्वन्द्वे पाद्यं देवी ददाम्यहम्। ओम श्री वाराही परदेव्यै नमो नमः। పాదయోః పాద్యం సమర్పయామి. ఒక పుష్పంతో నీళ్ళని తీసుకోండి. జలం శంఖ గర్భస్థితం అమ్మవారికి చూపించండి. మనస్సులో అమ్మవారి హస్తాలకి నీళ్ళని ఇస్తున్నట్టుగా భావించుకొని నీళ్లు అమ్మవారి ముందు వదిలిపెట్టండి. హస్తయోః అర్ఘ్యం సమర్ప చెప్పండి. పుణ్య తీర్థోదకం భావించుకొని ఆ నీళ్ళని అమ్మవారికి చూపించి 3 సార్లుగా అమ్మవారి ముందు వదిలిపెట్టండి పుష్పంతో. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. తోదకం తర్వాత మామూలు నీళ్ళు చల్లండి, కొబ్బరి నీళ్ళు చల్లిన తర్వాత. ఓం నధిక్రావన్నోకారుషం విష్ణారస్వస్య వాజినః సురభినాముఖాకరప్రణ ఆయుగుం సితార్షద శుద్ధోదకేన స్నానం సమర్పయామి. వస్త్రం ఉపైతుమాం దేవసఖ కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోస్మి రాష్ట్రేస్మిన్ కీర్తిమృద్ధిం దదాతు మే. అందరూ చెప్పండి. ధరణి విద్యుత్ అంగ జటాధరే. ఓం శ్రీ మహాలక్ష్మీ మహాకాళీ మహాసరస్వతి స్వరూపిణీ వారాహీ పరదేవతాయై నమో నమః. వస్త్రయుగ్మం సమర్పయామి. అమ్మవారికి వస్త్రయుగ్మం సమర్పయామి. నిత్యపుష్టాం కరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామిహోపక్వయే శ్రియం. అందరూ చెప్పండి. కస్తూరి కుంకుమైః యుక్తం ఘనసార విమిశ్రితం ప్రదాస్య పుండరీకాళసముద్రస్య గృహ ఇమే మహాలక్ష్మీ మహాకాళీ మహా మనసక్కా మమాకోతిం వాచ సత్యమశీమహే పశూనాగం రూపమన్నస్య మహిశ్రీ శ్రియదాంగశః. చెప్పండి. తురీయాయ నమః. గుల్భౌ పూజయామి. ఓం పీఠాత్మికాయై నమః. జానూని పూజయామి. ఓం ఉన్మత్త భైరవాంగస్థాయై నమః. ఊరుం పూజయామి. ఓం సింహవాహనాయై నమః. కటిం పూజయామి. ఓం నీలాస్యాయై నమః. నాభిం పూజయామి. ఓం పంచమ్యై నమః. ఉదరం పూజయామి. ఓం పరమేశ్వర వల్లభాయై నమః. హృదయం పూజయామి. ఓం ఘనస్తన సమోపేతాయై నమః. స్తనౌ పూజయామి. ఓం ముసలధారిణ్యై నమః. భుజద్వయం పూజయామి. లోచనాయై నమః. నేత్రే పూజయామి. ఓం చింతితార్థప్రదాయిన్యై నమః. కర్ణౌ పూజయామి. ఓం అశుభవారిణ్యై నమో నమః. లలాటం పూజయామి. ఓం వరాహవదనాయై నమః. శిరః పూజయామి. ఓం శత్రునాశిన్యై నమో నమః. సర్వాణ్యంగాని పూజయామి. ఓం భవాయ దేవాయ నమః. ఓం శర్వాయ దేవాయ నమః. ఓం ఈశానాయ దేవాయ నమః. ఓం పశుపతేర్దేవాయ నమః. ఓం రుద్రాయ దేవాయ నమః. ఓం ఐం గ్లౌం వసుధాయ నమః. ఓం ఐం గ్లౌం వశ్యాయ నమః. ఓం ఐం గ్లౌం వసుంధరాయ నమః. ఓం ఐం గ్లౌం వీతిహూతాయ నమః. ఓం ఐం గ్లౌం వీతరాగాయ నమః. ఓం ఐం ప్రియాయ నమః. ఓం ఐం గ్లౌం కామ్యాయ నమః. ఓం ఐం గ్లౌం కామ్యాయ నమో నమః. ఓం ఐం గ్లౌం నమః. ఓం ఐం గ్లౌం వామాయ నమః. ఓం ఐం గ్లౌం గురుకుల్లాయ నమః. ఓం ఐం గ్లౌం కళావత్యై నమః. ఓం ఐం గ్లౌం ధ్యాన్యై నమః. ఓం ఐం గ్లౌం భువాయ నమః. ఐం గ్లౌం శక్త్యై నమః. ఓం ఐం గ్లౌం మేధాయై నమః. ఓం ఐం గ్లౌం తపస్విన్యై నమః. ఓం ఐం గ్లౌం తమాయై నమః. ఓం ఐం గ్లౌం రక్తాయై నమః. ఓం ఐం గ్లౌం లజ్జాయై నమః. ఓం ఐం గ్లౌం సుధాయై నమః. ఓం ఐం గ్లౌం శివ్యై నమః. ఓం ఐం గ్లౌం దుర్గాయై నమః. ఓం ఐం గ్లౌం అభయాయై నమః. ఓం అభయాయై నమః. ఓం ఐం గ్లౌం భైరవే నమః. ఓం ఐం గ్లౌం భైరవే నమః. ఓం ఐం గ్లౌం భయంకరాయ నమః. ఓం ఐం గ్లౌం పట్యై నమః. ఓం ఐం గ్లౌం రుద్రాయ నమః. ఓం ఐం గ్లౌం ఘోషణాయ నమః. ఓం ఐం గ్లౌం ఘోరాయ నమః. ఓం ఐం గ్లౌం ఘోషిత్యై నమః. ఓం ఐం గ్లౌం ఘోరసంయుతాయ నమః. ఓం ఐం గ్లౌం ఘనాయ నమః. ఓం ఐం గ్లౌం ఘోరయుక్తాయ నమః. ఓం ఐం గ్లౌం ఘనాయ నమః. ఓం ఐం గ్లౌం వాయువ్యే నమః. ఓం ఐం గ్లౌం ఉత్తర. ఓం ఐం గ్లౌం త్రయే నమః. ఓం ఐం గ్లౌం గిరే నమః. ఓం ఐం గ్లౌం కళాయ నమః. ఓం ఐం ग्लौं अह्लियायै नमः। ॐ ऐं ग्लौं मृत्यु। ॐ ऐं ग्लौं बालायै नमः। ॐ ऐं ग्लौं चतुरङ्गबलोत्कटायै नमः। ॐ ऐं ग्लौं सत्यायै नमः। ॐ ऐं ग्लौं अक्षरायै नमः। ॐ ऐं ग्लौं आदिमेधायै नमः। ॐ ऐं ग्लौं धात्रे नमः। ॐ ऐं ग्लौं मूत्र्यै नमः। ॐ ऐं ग्लौं परायै नमः। ॐ ऐं ग्लौं पटवे नमः। ॐ ऐं ग्लौं क्षेत्रज्ञायै नमः। ॐ ऐं ग्लौं कविपिण्यै नमः। ॐ ऐं ग्लौं ज्येष्ठायै नमः। ॐ ऐं ग्लौं दुराधर्षायै नमः। ॐ ऐं ग्लौं धुरन्धरायै नमः। ॐ ऐं ग्लौं मालिन्यै नमः। ॐ ऐं ग्लौं मात्रे नमः। ॐ ऐं ग्लौं माननीयायै नमः। ॐ ऐं ग्लौं मनस्विन्यै नमः। ॐ ऐं ग्लौं मधोत्कटायै नमः। ॐ ऐं ग्लौं मन्युकर्त्यै नमः। ॐ ऐं ग्लौं मनुरूपायै नमः। ॐ ऐं ग्लौं मनोजवायै नमः। ॐ ऐं ग्लौं मेधस्विन्यै नमः। ॐ ऐं ग्लौं मध्यदायै नमः। ॐ ऐं ग्लौं मधुपायै नमः। ॐ ऐं ग्लौं मङ्गलायै नमः। ॐ ऐं ग्लौं अमरायै नमः। ॐ ऐं ग्लौं मायायै नमः। ॐ ऐं ग्लौं मात्रे नमः। ॐ ऐं ग्लौं अमरायै नमः। ॐ ऐं ग्लौं मृडान्यै नमः। ॐ ऐं ग्लौं महिलायै नमः। ॐ ऐं ग्लौं मूर्त्यै नमः। ॐ ऐं ग्लौं महादेव्यै नमः। ॐ ऐं ग्लौं मोहगत्यै नमः। ॐ ऐं ग्लौं मन्ये नमः। ॐ ऐं ग्लौं मृत्युञ्जयायै नमः। ॐ ऐं ग्लौं अमलायै नमः। ॐ ऐं ग्लौं मांसलायै नमः। ॐ ऐं ग्लौं मानवायै नमः। ॐ ऐं ग्लौं मूलायै नमः। ॐ ऐं ग्लौं महारात्रे नमः। ॐ ऐं ग्लौं मदालसायै नमः। ॐ ऐं ग्लौं मृगाङ्कायै नमः। ॐ ऐं ग्लौं मीनकायै नमः। ॐ ऐं ग्लौं महिषघ्ने नमः। ॐ ऐं ग्लौं मदन्तिकायै नमः। ॐ ऐं ग्लौं मूकशापहायै नमः। ॐ ऐं ग्लौं वृषभाषापहारै नमः। ॐ ऐं ग्लौं मोघरूपायै नमः। ॐ ऐं ग्लौं मदापहायै नमः। ॐ ऐं ग्लौं मृत्युपहायै नमः। ॐ ऐं ग्लौं मलापहायै नमः। ॐ ऐं ग्लौं सिंहासनायै नमः। ॐ ऐं ग्लौं वृक्षासनायै नमः। ॐ ऐं ग्लौं महिषासनायै नमः। ॐ ऐं ग्लौं व्याघ्राननायै नमः। ॐ ऐं ग्लौं क्रोडाननायै नमः। ॐ ऐं ग्लौं धुन्यै नमः। ॐ ऐं ग्लौं धरण्यै नमः। ॐ ऐं ग्लौं धारिण्यै नमः। ॐ ऐं ग्लौं धेनवे नमः। ॐ ऐं ग्लौं धरित्र्यै नमः। ॐ ऐं ग्लौं धावन्यै नमः। ॐ ऐं ग्लौं धभाग्यै नमः। ॐ ऐं ग्लौं धर्मध्वनायै नमः। ॐ ऐं ग्लौं ध्यानपरायै नमः। ॐ ऐं ग्लौं ध्यानप्रत्यायै नमः। ॐ ऐं ग्लौं धराप्रदायै नमः। ॐ ऐं ग्लौं पापनाशिन्यै नमः। ॐ ऐं ग्लौं दोषनाशिन्यै नमः। ॐ ऐं ग्लौं रिपुनाशिन्यै नमः। ॐ ऐं ग्लौं व्याधिनाशिन्यै नमः। ॐ ऐं ग्लौं सिद्धिदायिन्यै नमः। ॐ ऐं ग्लौं कलारूपिण्यै नमः। ॐ ऐं ग्लौं काष्ठारूपिण्यै नमः। ॐ ऐं ग्लौं क्षमारूपिण्यै नमः। ॐ ऐं ग्लौं पक्षरूपिण्यै नमः। ॐ ऐं ग्लौं महोरूपिण्यै नमः। ॐ ऐं ग्लौं त्रिरूपिण्यै नमः। ॐ ऐं ग्लौं श्वासरूपिण्यै नमः। ॐ ऐं ग्लौं समृद्धायै नमः। ॐ ऐं ग्लौं सुभजायै नमः। ॐ ऐं ग्लौं रौद्र्यै नमः। ॐ ऐं ग्लौं राधायै नमः। ॐ ऐं ग्लौं रागायै नमः। ॐ ऐं ग्लौं रमायै नमः। ॐ ऐं ग्लौं शरण्यै नमः। ॐ ऐं ग्लौं रमायै नमः। ॐ ऐं ग्लौं रजन्यै नमः। ॐ ऐं ग्लौं शरण्यै नमः। ॐ ऐं ग्लौं रक्षिण्यै नमः। ॐ ऐं ग्लौं रमायै नमः। ॐ ऐं ग्लौं रविमध्यगायै नमः। ॐ ऐं ग्लौं रजन्यै नमः। ॐ ऐं ग्लौं रमण्यै नमः। ॐ ऐं ग्लौं रेवायै नमः। ॐ ऐं ग्लौं रञ्जिन्यै नमः। ॐ ऐं ग्लौं रमायै नमः। ॐ ऐं ग्लौं रोषायै नमः। ॐ ऐं ग्लौं रोषवत्यै नमः। ॐ ऐं ग्लौं रूक्षायै नमः। ॐ ऐं ग्लौं गिरिराज्यप्रदायै नमः। ॐ ऐं ग्लौं रतायै नमः। ॐ ऐं ग्लौं वृक्षायै नमः। ॐ ऐं ग्लौं रूपवत्यै नमः। ॐ ऐं ग्लौं रस्यायै नमः। ॐ ऐं ग्लौं रुद्राङ्ग्यै नमः। ॐ ऐं ग्लौं रणवण्डितायै नमः। ॐ ऐं ग्लौं गङ्गायै नमः। ॐ ऐं ग्लौं यमुनायै नमः। ॐ ऐं ग्लौं सरस्वत्यै नमः। ॐ ऐं ग्लौं सप्तायै नमः। ॐ ऐं ग्लौं मध्ये नमः। ॐ ऐं ग्लौं गण्डक्यै नमः। ॐ ऐं ग्लौं तुङ्गभद्रायै नमः। ॐ ऐं ग्लौं कावेर्यै नमः। ॐ ऐं ग्लौं कौशिक्यै नमः। ॐ ऐं ग्लौं पटवे नमः। ॐ ऐं ग्लौं खट्वायै नमः। ॐ ऐं ग्लौं मृगवत्यै नमः। ॐ ऐं ग्लौं चारायै नमः। ॐ ऐं ग्लौं सहस्राक्षे नमः। ॐ ऐं ग्लौं वरदद्धनायै नमः। ॐ ऐं ग्लौं सर्वज्ञायै नमः। ॐ ऐं ग्लौं शाङ्कर्यै नमः। ॐ ऐं ग्लौं शास्त्रे नमः। ॐ ऐं ग्लौं जटाधारण्यै नमः। ॐ ऐं ग्लौं योरदायै नमः। ॐ ऐं ग्लौं यावत्यै नमः। ॐ ऐं ग्लौं सौरभ्यै नमः। ॐ ऐं ग्लौं कुब्जायै नमः। ॐ ऐं ग्लौं वक्रतुण्डायै नमः। ॐ ऐं ग्लौं वधोत्यदायै नमः। ॐ ऐं ग्लौं चन्द्रापीडायै नमः। ॐ ऐं ग्लौं वेदवेद्यायै नमः। ॐ ऐं ग्लौं सञ्जिन्यै नमः। ॐ ऐं ग्लौं नीललोहितायै नमः। ॐ ऐं ग्लौं ध्यानातीतायै नमः। ॐ ऐं ग्लौं अपरिच्छेद्यायै नमः। ॐ ऐं ग्लौं मृत्युरूपायै नमः। ॐ ऐं ग्लौं त्रिवर्गदायै नमः। ॐ ऐं ग्लौं अरूपायै नमः। ॐ ऐं ग्लौं बहुरूपायै नमः। ॐ ऐं ग्लौं नानारूपायै नमः। ॐ ऐं ग्लौं नटनायै नमः। ॐ ऐं ग्लौं वृषाकपये नमः। ॐ ऐं ग्लौं वृषारूढायै नमः। ॐ ऐं ग्लौं वृषेष्ये नमः। ॐ ऐं ग्लौं वृषवाहनायै नमः। ॐ ऐं ग्लौं वृषप्रियायै नमः। ये नमः। ॐ ऐं ग्लौं नागचूडायै नमः। ॐ ऐं ग्लौं चक्षुष्यं देव्यै नमः। ॐ ऐं ग्लौं दुरावासायै नमः। ॐ ऐं ग्लौं दुःखहन्त्र्यै नमः। ॐ ऐं ग्लौं दुराराध्यायै नमः। ॐ ऐं ग्लौं दवीयस्यै नमः। ॐ ऐं ग्लौं दुरावासायै नमः। ॐ ऐं ग्लौं युवकरस्तायै नमः। ॐ ऐं ग्लौं तार्क्ष्यै नमः। ॐ ऐं ग्लौं पाशुपत्यै नमः। ॐ ऐं ग्लौं कौणश्यै नमः। ॐ ऐं ग्लौं गुणपाशनायै नमः। ॐ ऐं ग्लौं कपर्दिन्यै नमः। ॐ ऐं ग्लौं कामकामायै नमः। ॐ ऐं ग्लौं कमनीयायै नमः। ॐ ऐं ग्लौं कलोज्ज्वलायै नमः। ॐ ऐं ग्लौं कर्कणायै नमः। ॐ ऐं ग्लौं कान्तायै नमः। ॐ ऐं ग्लौं कल्पायै नमः। ॐ ऐं ग्लौं अकल्प। ॐ ऐं ग्लौं गजारूढायै नमः। ॐ ऐं ग्लौं गजापहायै नमः। ॐ ऐं ग्लौं तत्प्रियायै नमः। ॐ ऐं ग्लौं तत्परायै नमः। ॐ ऐं ग्लौं रमायै नमः। ॐ ऐं ग्लौं स्वर्गास्वर्णाशिन्यै नमः। ॐ ऐं ग्लौं कालवञ्चिन्यै नमः। ॐ ऐं ग्लौं वामाङ्गायै नमः। ॐ ऐं ग्लौं नीलाङ्गायै नमः। ॐ ऐं ग्लौं अनङ्गरूपिण्यै नमः। ॐ ऐं ग्लौं साङ्गोपाङ्गायै नमः। ॐ ऐं ग्लौं सारङ्गायै नमः। ॐ ऐं ग्लौं रङ्गरूपिण्यै नमः। ॐ ऐं ग्लौं भद्रायै नमः। ॐ ऐं ग्लौं सुभद्रायै नमः। ॐ ऐं ग्लौं भद्राक्षे नमः। ॐ ऐं ग्लौं सिंहिकायै नमः। ॐ ऐं ग्लौं विनतायै नमः। ॐ ऐं ग्लौं आदित्यै नमः। ॐ ऐं ग्लौं हृदायै नमः। ॐ ऐं ग्लौं अवध्यायै नमः। ॐ ऐं ग्लौं सुपत्यायै नमः। ॐ ऐं ग्लौं गद्यप्रियायै नमः। ॐ ऐं ग्लौं पद्यप्रियायै नमः। ॐ ऐं ग्लौं प्रसवे नमः। ॐ ऐं ग्लौं वैष्णवे नमः। ॐ ऐं ग्लौं जागृत्यै नमः। ॐ ऐं ग्लौं नित्यै नमः। ॐ ऐं ग्लौं धनञ्जये नमः। ॐ ऐं ग्लौं दुर्वलितायै नमः। ॐ ऐं ग्लौं दुर्गायै नमः। ॐ ऐं ग्लौं अद्वयवादिन्यै नमः। ॐ ऐं ग्लौं चरायै नमः। ॐ ऐं ग्लौं मचरायै नमः। ॐ ऐं ग्लौं अनन्तायै नमः। ॐ ऐं ग्लौं पुष्ट्यै नमः। ॐ ऐं ग्लौं उन्मत्तायै नमः। ॐ ऐं ग्लौं कमलायै नमः। ॐ ऐं ग्लौं अलसायै नमः। ॐ ऐं ग्लौं धारिण्यै नमः। ॐ ऐं ग्लौं तारकान्तकायै नमः। ॐ ऐं ग्लौं परमात्मने नमः। ॐ ऐं ग्लौं कुब्जलोचनायै नमः। ॐ ऐं ग्लौं इन्दवे नमः। ॐ ऐं ग्लौं हिरण्यकवचायै नमः। ॐ ऐं ग्लौं व्यवस्थायै नमः। ॐ ऐं ग्लौं व्यवसायिकायै नमः। ॐ ऐं ग्लौं ईशनन्दायै नमः। ॐ ऐं ग्लौं नद्ये नमः। ॐ ऐं ग्लौं नाभ्ये नमः। ॐ ऐं ग्लौं यक्षिण्यै नमः। ॐ ऐं ग्लौं सर्पिण्यै नमः। ॐ ऐं ग्लौं वर्त्यै नमः। ॐ ऐं ग्लौं सुधायै नमः। ॐ ऐं ग्लौं सुरायै नमः। ॐ ऐं ग्लौं विश्वसहायै नमः। ॐ ऐं ग्लौं सुवर्णायै नमः। ॐ ऐं ग्लौं अङ्गदधारिण्यै नमः। ॐ ऐं ग्लौं जनन्यै नमः। ॐ ऐं ग्लौं प्रीतिभाग्येश्य। ॐ ऐं ग्लौं सुग्रीवायै नमः। ॐ ऐं ग्लौं हव्यवाहायै नमः। ॐ ऐं ग्लौं प्रलापिन्यै नमः। ॐ ऐं ग्लौं नमस्यायै नमः। ॐ ऐं ग्लौं माधवन्यै नमः। ॐ ऐं ग्लौं ज्येष्ठायै नमः। ॐ ऐं ग्लौं शिशिरायै नमः। ॐ ऐं ग्लौं ज्वालिन्यै नमः। ॐ ऐं ग्लौं रुच्यै नमः। ॐ ऐं ग्लौं ॐ ऐं ग्लौं शुक्ये नमः। ॐ ऐं ग्लौं हेक्त्र्यै नमः। ॐ ऐं ग्लौं विक्ये। ॐ ऐं ग्लौं नभोयान्यै नमः। ॐ ऐं ग्लौं सुग्लौं कन्यायै नमः। ॐ ऐं ग्लौं गुरवे नमः। ॐ ऐं ग्लौं गुरुधर्यै नमः। ॐ ऐं ग्लौं कोणायै नमः। ॐ ऐं ग्लौं गोरक्षकायै नमः। ॐ ऐं ग्लौं कोविदाङ्गत्यै नमः। ॐ ऐं ग्लौं क्रातिक्यै नमः। ॐ ऐं ग्लौं कृतिकृते नमः। ॐ ऐं ग्लौं गोष्ठ्यै नमः। ॐ ऐं ग्लौं गर्भरूपायै नमः। ॐ ऐं ग्लौं गणेशिन्यै नमः। ॐ ऐं ग्लौं आरङ्गर्यै नमः। ॐ ऐं ग्लौं पादान्ताय नमः। ॐ ऐं ग्लौं धारसे नमः। ॐ ऐं ग्लौं सूर्यक्रान्ताय नमः। ॐ ऐं ग्लौं नलिते नमः। ॐ ऐं ग्लौं नागयज्ञाय नमः। ॐ ऐं ग्लौं शतमोदक्रवारुणाय नमः। ॐ ऐं ग्लौं आदित्यवयाय नमः। ॐ ऐं ग्लौं गोलाहाय ग्लौं कालारुण्याय नमः। ॐ ऐं ग्लौं कोटिन्याय नमः। ॐ ऐं ग्लौं उपनागहाय नमः। ॐ ऐं ग्लौं हनाय नमः। ॐ ऐं ग्लौं अश्वत्थदिग्रहाय नमः। ॐ ऐं ग्लौं नाट्यं ग्लौं रात्र्यै नमः। ॐ ऐं ग्लौं शूलभाय नमः। ॐ ऐं ग्लौं शाङ्गाय नमः। ॐ ऐं ग्लौं सौभाग्यप्रदे नमः। ॐ ऐं ग्लौं गणेशाय नमः। ॐ ऐं ग्लौं नासिकेताय नमः। ॐ ऐं ग्लौं शान्ताय नमः। ॐ ऐं ग्लौं भैरव्यै नमः। ॐ ऐं ग्लौं राख्याय नमः। ॐ ऐं ग्लौं भुजाय नमः। ॐ ऐं ग्लौं हस्तकपालकाय नमः। ॐ ऐं ग्लौं सौषुप्रूपाय नमः। ॐ ऐं ग्लौं कौशिकरूपिणे नमः। ॐ ऐं ग्लौं अश्विनायै नमः। ॐ ऐं ग्लौं पात्रिवताङ्गी नमः। ॐ ऐं ग्लौं मन्द्ये नमः। ॐ ऐं ग्लौं हारियोजनायै नमः। ॐ ऐं ग्लौं प्रतिप्रस्थानायै नमः। ॐ ऐं ग्लौं शुक्रायै नमः। ॐ ऐं ग्लौं सामिध्येन्यै नमः। ॐ ऐं ग्लौं समिधे नमः। ॐ ऐं ग्लौं सामायै नमः। ॐ ऐं ग्लौं होत्रे नमः। ॐ ऐं ग्लौं मध्वरे नमः। ॐ ऐं ग्लौं उद्गात्रे नमः। ॐ ऐं ग्लौं मेष्ठ्वे नमः। ॐ ऐं ग्लौं योधरिकायै नमः। ॐ ऐं ग्लौं अग्निध्राम्यै नमः। ॐ ऐं ग्लौं अच्छावकायै नमः। ॐ ऐं ग्लौं अष्टावचे नमः। ॐ ऐं ग्लौं ग्रामस्थिते नमः। ॐ ऐं ग्लौं प्रर्थकायै नमः। ॐ ऐं ग्लौं सुब्रह्मण्यायै नमः। ॐ ऐं ग्लौं ब्राह्मणायै नमः। ॐ ऐं ग्लौं मैत्रावरुणायै नमः। ॐ ऐं ग्लौं अमीक्षिकायै नमः। ॐ ऐं ग्लौं वृषद्धाध्यायै नमः। ॐ ऐं ग्लौं हव्यायै नमः। ॐ ऐं ग्लौं कव्यायै नमः। ॐ ऐं ग्लौं चरवे नमः। ॐ ऐं ग्लौं पयसे नमः। ॐ ऐं ग्लौं जुहुते नमः। ॐ ऐं ग्लौं उपभृते नमः। ॐ ऐं ग्लौं ब्रह्मण्ये नमः। ॐ ऐं ग्लौं दशायै नमः। ॐ ऐं ग्लौं दरेदरायै नमः। ॐ ऐं ग्लौं दास्विन्यै नमः। ॐ ऐं ग्लौं पुरोडाशायै नमः। ॐ ऐं ग्लौं बहुशीर्षकायै नमः। ॐ ऐं ग्लौं प्रोक्षण्यै नमः। ॐ ऐं ग्लौं ब्रह्मैक्यन्यै नमः। ॐ ऐं ग्लौं अग्निजिह्वायै नमः। ॐ ऐं ग्लौं दर्भरोमायै नमः। ॐ ऐं ग्लौं ब्रह्मशीर्षायै नमः। ॐ ऐं ग्लौं महोदर्यै नमः। ॐ ऐं ग्लौं अमृतप्रकाशिकायै नमः। ॐ ऐं ग्लौं नारायण्यै नमः। ॐ ऐं ग्लौं नग्नायै नमः। ॐ ऐं ग्लौं दिगम्बरायै नमः। ॐ ऐं ग्लौं ओदङ्गर्यै नमः। ॐ ऐं ग्लौं चतुर्वेदरूपिण्यै नमः। ॐ ऐं ग्लौं श्रुत्यै नमः। ॐ ऐं ग्लौं अरम्बायै नमः। ॐ ऐं ग्लौं अष्टादशभुजायै नमः। ॐ ऐं ग्लौं रम्यायै नमः। ॐ ऐं ग्लौं सत्यायै नमः। ॐ ऐं ग्लौं गगनचारिण्यै नमः। ॐ ऐं ग्लौं भीमवक्त्राय नमः। ॐ ऐं ग्लौं कीर्ते नमः। ॐ ऐं ग्लौं आकृष्णायै नमः। ॐ ऐं ग्लौं पिङ्गळायै नमः। ॐ ऐं ग्लौं कृष्णमूर्धायै नमः। ॐ ऐं ग्लौं महामूर्धायै नमः। ॐ ऐं ग्लौं घोरमूर्धायै नमः। ॐ ऐं ग्लौं भयाननायै नमः। ॐ ऐं ग्लौं घोराननायै नमः। ॐ ऐं ग्लौं घोरजिह्वायै नमः। ॐ ऐं ग्लौं घोररावायै नमः। ॐ ऐं ग्लौं महाव्रतायै नमः। ॐ ऐं ग्लौं दीप्तान्यायै नमः। ॐ ऐं ग्लौं चण्डप्रकरणाय नमः। ॐ ऐं ग्लौं जट्ये नमः। ॐ ऐं ग्लौं सुरभ्ये नमः। ॐ ऐं ग्लौं सौलभ्ये नमः। ॐ ऐं ग्लौं वीक्ष्ये नमः। ॐ ऐं ग्लौं छायायै नमः। ॐ ऐं ग्लौं सन्ध्यायै नमः। ॐ ऐं ग्लौं मांसायै नमः। ॐ ऐं ग्लौं कृष्णायै नमः नमः। ॐ ऐं ग्लौं भयावहायै नमः। ॐ ऐं ग्लौं भीषणायै नमः। ॐ ऐं ग्लौं दानवेन्द्रघ्ने नमः। ॐ ऐं ग्लौं जन्महायै नमः। ॐ ऐं ग्लौं अक्षोभ्यायै नमः। ॐ ऐं ग्लौं आह्लादिन्यै नमः। ॐ ऐं ग्लौं कन्यायै नमः। ॐ ऐं ग्लौं पवित्रायै नमः। ॐ ऐं ग्लौं रूपिण्यै नमः। ॐ ऐं ग्लौं शुभायै नमः। ॐ ऐं ग्लौं कन्यादेव्यै नमः। ॐ ऐं ग्लौं सुरादेव्यै नमः। ॐ ऐं ग्लौं भीमादेव्यै नमः। ॐ ऐं ग्लौं मदन्तिकायै नमः। ॐ ऐं ग्लौं शाकम्भर्यै नमः। ॐ ऐं ग्लौं महाश्वेतायै नमः। ॐ ऐं ग्लौं धूमायै नमः। ॐ ऐं ग्लौं धूमेश्वर्यै नमः। ॐ ऐं ग्लौं ईश्वर्यै नमः। ॐ ऐं ग्लौं महासूर्यै नमः। ॐ ऐं ग्लौं श्मशानवासिन्यै नमः। ॐ ऐं ग्लौं दीप्तायै नमः। ॐ ऐं ग्लौं चितिसंस्थायै नमः। ॐ ऐं ग्लौं चितिप्रियायै नमः। ॐ ऐं ग्लौं कपालहस्तायै नमः। ॐ ऐं ग्लौं खट्वाङ्गायै नमः। ॐ ऐं ग्लौं खड्गिन्यै नमः। ॐ ऐं ग्लौं शूलिन्यै नमः। ॐ ऐं ग्लौं हालिन्यै नमः। ॐ ऐं ग्लौं कान्तारिण्यै नमः। ॐ ऐं ग्लौं महायोगिन्यै नमः। ॐ ऐं ग्लौं योगमार्गायै नमः। ॐ ऐं ग्लौं युगग्रहाय नमः। ॐ ऐं ग्लौं धूम्रकेतवे नमः। ॐ ऐं ग्लौं महास्यायै नमः। ॐ ऐं ग्लौं आयुषे नमः। ॐ ऐं ग्लौं युगानां परिवर्तिन्यै नमः। ॐ ऐं ग्लौं अङ्गारण्यै नमः। ॐ ऐं ग्लौं अङ्कुशगाय नमः। ॐ ऐं ग्लौं घण्टावर्णायै नमः। ॐ ऐं ग्लौं चक्रिण्यै नमः। ॐ ऐं ग्लौं वेताल्यै नमः। ॐ ऐं ग्लौं ब्रह्मवेतालिकाय नमः। ॐ ऐं ग्लौं महावेतालिकायै नमः। ॐ ऐं ग्लौं विद्याराज्ञे नमः। ॐ ऐं ग्लौं मोहराज्ञे नमः। ॐ ऐं ग्लौं बहूदर्यै नमः। ॐ ऐं ग्लौं भूतायै नमः। ॐ ऐं ग्लौं भव्यायै नमः। ॐ ऐं ग्लौं भविष्यायै नमः। ॐ ऐं ग्लौं साङ्ख्यायै नमः। ॐ ऐं ग्लौं योगायै नमः। ॐ ऐं ग्लौं तपसे नमः। ॐ ऐं ग्लौं दमायै नमः। ॐ ऐं ग्लौं आध्यात्मायै नमः। ॐ ऐं ग्लौं अधिदेव जृम्भिण्यै नमः। ॐ ऐं ग्लौं मोहिन्यै नमः। ॐ ऐं ग्लौं जयायै नमः। ॐ तायै नमः। ॐ ऐं ग्लौं मूर्च्छायै नमः। ॐ ऐं ग्लौं मूर्छन्यै नमः। ॐ ऐं ग्लौं धर्मिण्यै नमः। ॐ ऐं ग्लौं दमन्यै नमः। ॐ ऐं ग्लौं दम्यायै नमः। ॐ ऐं ग्लौं भेदिन्यै नमः। ॐ ऐं ग्लौं तामिन्यै नमः। ॐ ऐं ग्लौं तप्यै नमः। ॐ ऐं ग्लौं बन्धिन्यै नमः। ॐ ऐं ग्लौं बाधिन्यै नमो नमः। ॐ ऐं ग्लौं बन्धायै नमः। ॐ ऐं ग्लौं बोधातीतायै नमः। ॐ ऐं ग्लौं बुधप्रियायै नमः। ॐ ऐं ग्लौं हरिङ्गे नमः। ॐ ऐं ग्लौं हारिङ्गे नमः। ॐ ऐं ग्लौं हन्त्रे नमः। ॐ ऐं ग्लौं धरिण्ये नमः। ॐ ऐं ग्लौं धरायै नमः। ॐ ऐं ग्लौं विसाधिन्ये नमः। ॐ ऐं ग्लौं साधिन्ये नमः। ॐ ऐं ग्लौं सन्ध्यायै नमः। ॐ ऐं ग्लौं सन्तोपदन्ये नमः। ॐ ऐं ग्लौं प्रियायै नमः। ॐ ऐं ग्लौं रेवत्ये नमः। ॐ ऐं ग्लौं चौरिण्ये नमः। ॐ ऐं ग्लौं चार्ये नमः। ॐ ऐं ग्लौं शाङ्कर्ये नमः। ॐ ऐं ग्लौं चर्ममेख्ये नमः। ॐ ऐं ग्लौं निर्लेपायै नमः। ॐ ऐं ग्लौं ॐ ऐं ग्लौं विश्वगर्भायै नमः। ॐ ऐं ग्लौं विलक्षणायै नमः। ॐ ऐं ग्लौं परमात्मने नमः। ॐ ऐं ग्लौं परेशान्यै नमः। ॐ ऐं ग्लौं परायै नमः। ॐ ऐं ग्लौं पारायै नमः। ॐ ऐं ग्लौं परन्तपायै नमः। ॐ ऐं ग्लौं संसारसेतवे नमः। ॐ ऐं ग्लौं क्रूराक्षे नमः। ॐ ऐं ग्लौं मूर्छायै नमः। ॐ ऐं ग्लौं मुक्तायै नमः। करिष्ये। ॐ वराह्ये नमः। ॐ वराहवदनायै नमः। ॐ वररूपिण्यै नमः। ॐ क्रोडाननायै नमः। ॐ कोलमुख्यै नमः। ॐ जगदम्बायै नमः। ॐ तारुण्यै नमः। धूपमाघ्रापयामि। धुरसि धुरधुबन्धं धुरवदङ्गो अस्मान् धुर्वचिदन्धोर्वयं वयं धुर्वम् आपश्रयन्त स्निग्धानि च केतवस मे गृहे निधिदेवी मातरं श्रियं वासय मे कुले। भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। महालक्ष्मी महाकाली महासरस्वती स्वरूपिणी वाराही परदेवतायै नमो नमः। प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। नमसि कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो నమస్తే రుద్రరూపేభ్యः. అందరూ కూడా హారతులు అక్కడ అద్దన్నమ్మ, అక్కడ అద్దన్నమ్మ దేవునికి, దేవునికి అద్దం. నీ తర్వాత ఇప్పుడు ఒక్క నీళ్ళు. నమః పార్వతీపతే హర హర మహాదేవ. वाराही माता की, श्यामला माता की, ललिता त्रिपुर सुंदरी माता की, राजा रामचंद्र भगवान की। विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननावादरिदानि परिषि अग्ने त्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां अव्यस्य तस्सि स्वाञ्चाग्ने तर्वं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयि जोनशिक्तं तवेन्द्र विष्णो पदे लक्ष्मीं क्षीरसमुद्रवनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधर श्रीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशौपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु। दण्डनाथा च संकेता समयेश्वरी तथा समय संकेता वाराही पोत्रिणी शिवा वार्ताली च महासेना आज्ञाचक्रेश्वरी तथा महालक्ष्मी महाकाली महासरस्वती स्वरूपिणी वाराही పరదేవతాకి నమో నమః. కళ్ళకత్తుకొని ఆ అక్షతలు పూలు అమ్మవారి దగ్గర వేసేయండి. తమ దివ్య పాదారవిందయో సువర్ణ దివ్య మంత్ర పుష్పాక్షతాన్ సమర్పయామి. మళ్ళీ అక్షతలు తీసుకొని 3 సార్లు ప్రదక్షిణ చేయండి. యాని గాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రశ్యంతే ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః త్రాహి మాం కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर रक्ष रक्ष महेश्वरी आत्मपरक्ष नमस्काराञ्जलिं समर्पयात् तस्मै देवारासन्तां वयमन्ये देवेभ्यो वरदे वयमद्वेर्मानुषाः इष्टं च वीतं च उभे च नोद्या वा पृथिवी अगुंहसस्पादा जगतिर्वावस्येदञ्च नमो देवेभ्यः। ఆరాహి పరదేవతాయే నమో నమః. చామరం వీచయామి. అక్షతలు వేయండి. నృత్యం దర్శయామి. యస్య నిత్యానామోక్ష్యాదవః పూజా క్రియాదిషు నీనం సంపూర్ణదాంగ్యాతి సద్యో వందే మహేశ్వరి. మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వరి. ఆంధ్రల తీవ్ర కృపా శాంత వీక్షణ ప్రసాదమాత్త దుష్ట శిక్షణ మయి సూర్యో భ్రాజో దదాత్. స్వస్తి. ఓం శ్రీ వారాహి పరదేవతా ప్రీతయే సామవేద ప్రియే సామవేద సేవామవధారయ. ఓం షణ్ణో దేవీరభిష్టయ ఆపో భవతు సంగమ అధిబ్రువల్ అయం చ బ్రహ్మణస్పతిః. అన్నాయాయ విదయే గృహాణో అవ్యదాయే ఇహోదాసి బరీషి. స్వస్తి. అథ వారాహి ప్రీతయే రామాయణ సేవామవధ నిగ్రహణం సముద్రతరణం లంకాపురీ దాహనం పశ్చాద్రావణకుంభకర్ణ నిధనం ఏతద్ధి రామాయణం. స్వస్తి. వారాహి ప్రీతయే భారత సేవామవధ భరధరే ఆశాం భరనివాసే ఆనందరూపే అమిత ప్రతాపే.